येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मनुत्रयं नमस्कृत्य च वैयाकरणसिद्धान्तकौमुदीयं ऊधसो अनै इति सूत्रम् अस्माभिः ह्यः दृष्टम्। ऊधोऽन्तस्य बहुव्रीहेः अनङ्-आदेशः स्यात् स्त्रियाम् इति सूत्रार्थः। तत्र ऊधसः बहुव्रीहेः अनङ्-आदेशः स्त्रियाम् स्त्रीत्वविवक्षायाम् इति अस्माभिः दृष्टम्। तदाधारेण कस्यचित् एकस्य उदाहरणस्य आरम्भमपि वयं कृतवन्तः। तत्र ऊधस् शब्दान्त बहुव्रीहेः अनङ् इति अन्तादेशः भवति स्त्रीत्वे द्योत्ये इति सूत्रस्य आशयः। इति अनङ्गीकृते डाप् नीप् निषेधेषु प्राप्तेषु इति पर्यन्तं वयं ह्यः चर्चा कृता। तस्य आधारेण एतत् सामासिकीं प्रक्रियां वयं कृतवन्तः। कुण्ड ऊधस् इति भवति। कुण्ड इति मृत्तिकया निर्मित पात्रविशेषः। तत्र सादृश आकारः तत्र दृश्यते। यदा धेनोः सविशेषतां दर्शयति तत्र कुण्ड इव ऊधस् इति। कुण्ड इव इति तत्र अस्ति। तर्हि तत्र कुण्ड ऊधस् इति वयं दृष्टवन्तः। तत्र गुणे कुण्डोधस्, तस्य पुनः अनङ्-आदेशे कुण्डोध अन एवं कुण्डोधन् इति पर्यन्तं वयं ह्यः दृष्टवन्तः। ततः अग्रे अस्माभिः गन्तव्यम्। तत्र अग्रिमं सूत्रमस्ति बहुव्रीहेः ऊधसः ङीष् इति अग्रिमं सूत्रम्। बहुव्रीहेरूधसो ङीष् इति ङीष् प्रत्ययविधायकम् एवमस्ति। ङीप् अस्ति ङीष् अस्ति, प्रक्रियायां रूपे भेदः न भवति। तर्हि एषः प्रश्नः तु उपस्थितः भवति। तर्हि ङीप् भवति चेदपि इ इत्येव अवशिष्येत, ङीष् भवति चेदपि इ इत्येव अवशिष्येत, प्रक्रिया समाना भवति। तर्हि किमर्थं पुनः एवं ङीप् ङीष् इति अस्मान् किमर्थम् अस्माकं कष्टं भवति इति एकः विषयः तु भवितुमर्हति। एतस्य उत्तरं तु अहं पूर्वमपि उक्तवान् अस्मि। अनुबन्धलोपोत्तरं कदाचित् समानमेव भवति, परन्तु तत्र अनुबन्धयोजनं नाम तत्र वस्तुतः स्वरनिर्देशार्थं भवति, अन्यथा अन्यत् किमपि कार्यं तत्र भवेत् तस्य आधारेण इति भवेत्। तर्हि तदर्थमेव तत्र अनुबन्धकरणम् इति अस्ति। तत्रापि एवमस्ति। यदा ङीप् इति पित् भवति, ङीष् इति षित् भवति, तर्हि तत्रापि भेदः अस्ति। तत्रापि एकत्र यदा एवमस्ति, ङीप् प्रत्ययः करोति तर्हि तस्य किं भवति, पित् भवति। पित् भवति चेत् तत्र अनुदात्तस्वरः इति नियमः भवति। अपरत्र तु किं भवति, तस्य ङीप् करोति चेत् अनुदात्तस्वरः भवति।
यदि प्रत्ययस्वरः अन्तोदात्तः करणीयः तर्हि ङीष् प्रत्ययः भवति। तर्हि एवम् अन्तोदात्तत्वं षकारः इत् भवति षित् भवति चेत् भवति, पित् भवति चेत् ङीप् इति पित् भवति चेत् तत्र अनुदात्तस्वरः भवति। एवं तद् अस्माभिः अवगन्तव्यं सर्वत्र, अन्यथा मनसि एवं प्रश्नः न स्थापनीयः यथा अनुबन्धानां लोपोत्तरं समानमेव, ङीप् वा भवतु ङीषु वा भवतु ङीन् वा भवतु, तत्र अनुबन्धलोपोत्तरं तु इ इत्येव अवशिष्येत। तर्हि स्वरभेदनिमित्तं तत्र एवं किमस्ति इति, तत्र प्रत्ययेषु अनुबन्धानां विविधता भवति, तदस्माभिः ज्ञातव्यमस्ति। तर्हि तावदस्ति तत्र। पुनः अग्रे वयं गच्छामः। तत्र अग्रिमः विषयः तत्र बहुव्रीहेः ऊधसः ङीष् इति अग्रिमं सूत्रम्। तत्र वयं पश्यामः सूत्रम् एकवारम्। अत्र सूत्रसङ्ख्या अस्ति बहुव्रीहेर्ऊधसो ङीष् इति त्रिपदं सूत्रम्। तत्र बहुव्रीहेः इति पञ्चमी एकवचनम्, ऊधसः इति पञ्चमी एकवचनं, ङीष् इति प्रथमा एकवचनं। बहुव्रीहेः ऊधसः ङीष् इति त्रिपदं सूत्रम्। अनुपसर्जनात् इति अधिकारः। तत्र प्रत्ययः परश्च आद्युदात्तश्च ज्ञाप्रातिपदिकात् स्त्रियाम् अनुपसर्जनात् इति एते सर्वे अत्र अधिकाराः। तत्र एवं नियमः, ऊधशब्दान्तात् बहुव्रीहेः स्त्रियां ङीष् प्रत्ययः भवति इति काशिका। ऊधशब्दान्तात्, ऊधोन्तस्य बहुव्रीहेः, ऊधोन्तात् बहुव्रीहेः ङीष् स्यात् इति उक्तम्। ऊधोन्तात् बहुव्रीहेः, ऊधशब्दान्तात् बहुव्रीहेः स्त्रियां ङीष् प्रत्ययः भवति। ऊधशब्दः कुत्र भवति तत्र वयं जानीमः, वयं पूर्वं दृष्टवन्तः। ऊधसो अनङ् समासान्तः, अनो बहुव्रीहेः इति तत्र एतत् सर्वम् अस्माभिः दृष्टं। तर्हि वयं जानीमः। तर्हि अत्र ऊधशब्दान्तात् बहुव्रीहेः स्त्रियां ङीष् प्रत्ययः भवति इति अत्र काशिका। सिद्धान्तकौमुद्यां किं भवति, ऊधोन्तात् बहुव्रीहेः ङीष् स्यात् इति तत्र एवं तस्य विवरणमस्ति। उदाहरणं कुण्डोध्नी इति उदाहरणं भवति। तत्र पूर्वम् अस्माभिः कृतमस्ति। तत्र एवमस्ति, कुण्डोधन् इति भवति। कुण्डोधन् इति तत्र स्थिते कुण्डोध्नीघौ इति भवति। पश्यामः वयं, तस्मात् अयं प्रत्ययः इदानीं ङीष् प्रत्ययः, ङीषु प्रत्ययः भवति। ङीषु प्रत्ययः भवति चेत् तत्र एवं प्रथमवारं तत्र आगतं ङीष् प्रत्ययः इति मन्ये। कुण्डोधन् ङीष् इति भवति। कुण्डोधन् ङीष् इति स्थिते तत्र ङकारषकारयोः लोपः भवति। तर्हि किं भवति, कुण्डोधन इति भवति। तत्र पुनः अल्लोपो अनः इति सूत्रमस्ति। वयं जानीमः सूत्रं, यदा वयं राजन् शब्दे वयं दृष्टवन्तः अस्ति। तत्र कुत्रचित् अल्लोपो अनः इति सूत्रं भवन्तः जानन्ति। तत्र उभधा अकारस्य कुत्र यूष्णः इत्यत्र यूषन् शब्दे। सत्यं सत्यं, यूषन् इति शब्दः यदा अत्र अस्ति एव। तत्र अल्लोपो अनः इति तद् कौमुद्याः आदौ एव अस्ति इति भवन्तः सामान्यतः सर्वे जानन्ति। तेन कारणेन अहम् इदानीं विवरणं न करिष्यामि। तत्र अल्लोपो अनः इति सूत्रेण तत्र किं भवति, उपधा अकारस्य लोपः भवति। अत्र कुण्डोधन् शब्दस्य उपधा अकारः नाम नकारात् पूर्व अकारः, धकार उत्तर
नकारात् पूर्व यः मध्ये यः अकारः भवति अत्र यः अकारः अस्ति तस्य लोपः भवति। तस्य लोपः भवति चेत् किं भवति? कुण्डो ध इति भवति। अकारलोपः जातः, अकारस्य लोपः जातः, तर्हि हलन्तः भवति। तर्हि अनन्तरं पुनः न भवति। तदनन्तरम् अत्र एवं भवति। एवं भवति चेत् एवं तत्र भवति। एवं भवति चेत् किं भवति? तत्र पुनः कुण्डो इदं मिलित्वा कुण्डोध्नी इति भवति। कुण्डोध्नी इति प्रातिपदिकं भवति। तस्मात् सुप्रत्ययस्य लोपे कुण्डोध्नी इति तत्र रूपं भवति। कुण्डोध्नी इति तत्र यस्य शब्दस्य विवरणं तु मया ह्यः कृतम् इति कृत्वा वयम् इदानीम् अग्रे गन्तुं शक्नुमः। तर्हि कुण्डोध्नी इति शब्दः एवं प्रथम एकवचने रूपम्। अग्रे गच्छामः। तत्र कुण्डोध्नी इति अनन्तरं तत्र स्त्रियाम् इति किमर्थम् इति प्रश्नः। तत्र स्त्रियाम् इति किमर्थम्? स्त्रियाम् इति कुत्र स्त्रियाम् इति? ऊधसो अनङ् इत्यत्र ऊधसो अनङ् इति सूत्रे अनङ्गादेशः अनन्तरं तत्र अनन्तरं पुनः अत्र ङीष् प्रत्ययः स्त्रियाम् इति क्षम्यतां स्त्रियाम् इत्यत्र किमर्थम् एवं भवति? स्त्रीत्वविवक्षायामेव भवति। स्त्रीत्वविवक्षायामेव भवति तत्र। तर्हि तस्य लाभः कः इत्युक्ते तत्र एवमस्ति। अयं शब्दः कुण्डोधो धैनुकम् इत्यपि एकम् उदाहरणमस्ति। कुण्डोधो धैनुकम् इति अस्ति। तत्र एवमस्ति कुण्डोधौ धैनुकम् इत्यत्र तत्र किम् अस्ति? तस्य विग्रहवाक्यम् एवमस्ति। कुण्डोधो धैनुकम् इति कुण्डम् इव ऊधः यस्य तत् धेनूनां समूहः। तत्र कुण्डोधो धैनुकम् कुण्डम् इव ऊधः यस्य तत् इति बहुव्रीहिसमासः। तत्र तादृशानां धेनूनां समूहः इत्यर्थे कुण्डौधः इति शब्दः भवति। तत्र धैनुकम् इति विशेषणं भवति। धैनुकम् इत्यस्य विशेषणं भवति। धैनुकम् इति नपुंसकलिङ्गशब्दः। नपुंसकलिङ्गशब्दः अस्ति इति तस्य विशेषणमस्ति कुण्डौध। तत्र स्त्रीत्वविवक्षा नास्ति। स्त्रीत्वविवक्षा न भवति इति कृत्वा तत्र किं न भवति? तत्र ठक् प्रत्ययः भवति। तत्र ठक् प्रत्ययस्य पुनः क आदेशः भवति। वयं जानीमः इसुसुत्कान्तात् कः इति सूत्रमस्ति। तत्र कः आदेशः भवति तदा धैनुकम् इति शब्दः निष्पद्यते। तत्र उभयमपि न भवति। तत्र अनङ्गपि न भवति, अनङ्ग आदेशः अपि न भवति। कारणं तत्रापि स्त्रियाम् इति अधिकारः अस्ति। ङीषु प्रत्यय विधानमपि न भवति। तत्र अनङ्गविधाने स्त्रीत्वं भवति। मुख्यतः वस्तुतः अनङ्गादेशविषये एव स्त्रियाम् इत्यस्य अत्र चर्चा अस्ति। कारणं ङीषु विषये चर्चा करणीया नास्ति। कारणं वयं जानीमः तद् ङीष् प्रत्ययः तु स्पष्टरूपेण यत्र स्त्रीत्वविवक्षा भवति तत्रैव भवति। ऊधसो अनङ् इत्यत्र स्त्रियाम् इति तत्र विशेषतया तत्र उल्लेखः अस्ति। ऊधसो अनङ् इति स्त्रियाम् इति विशेष उल्लेखः प्रकरणात् भिन्नमस्ति खलु। पञ्चमाध्यायस्य चतुर्थपादस्य सूत्रमस्ति तत्र स्त्रियाम् इति अस्ति। तस्य लाभः नाम तत्र अनङ्गादेशः न भवति। तादृशस्थाने स्त्रीत्वम् अनङ्गादेशविधानार्थं स्त्रीत्वद्योतनम् अपेक्षितमस्ति, निमित्तमस्ति। यदि तत् नास्ति तर्हि नपुंसकत्वं यत्र भवति अन्यलिङ्गत्वं भवति तत्र तु न भवति इति स्त्रियाम् इत्यस्य एषः लाभः। अर्थात् अपरत्र स्त्रीत्वविवक्षां विहाय अन्यत्र इत्युक्ते अत्र नपुंसकलिङ्गस्य उदाहरणं दत्तमस्ति। इह अनङ्गपि न तद्विधौ स्त्रियाम् इति उपसंख्यानात् इति तत्र तद्विधौ स्त्रियाम् इति उपसंख्यानात् इति तत्र उक्तं। कारणं तत्र स्त्रियाम् इति उपसंख्यानमस्ति। तत्र
तेन कारणेन तत्र किं न भवति, तत्रापि न भवति, ङीष् प्रत्ययोपि स्त्रियाम् इति तत्र विशेषतया दत्तमस्ति। किमर्थं स्त्रियाम् इति एतस्य विवरणं दत्तं। तर्हि स्त्रियाम् इत्यधिकारेण, स्त्रियाम् इति विषयेण निर्देशेन सूचनेन कुण्डोधो धैनुकम् इत्यादि प्रयोगेषु तत्र किं भवति, स्त्रीलिङ्ग इतर लिङ्गेषु ङीष् प्रत्ययो वा तत्र अनङादेशो वा न स्यात् इति तदर्थं तत्र एतावदुक्त्वा एतत् सूत्रम् इदानीम् एषः विषयः अत्र सम्पन्नः। बहुव्रीहेरुधसो ङीष् इति ङीष् प्रत्ययः ऊधोन्दात् बहुव्रीहेः ङीष् स्यात् स्त्रियां कुण्डोध्नि स्त्रियां किं कुण्डोधो धैनुकम् इह अनङपि न तद्विधौ स्त्रियां वा इति उपसंख्यानात् इति उक्तं। तत्र एतावत्पर्यन्तम् उक्त्वा पुनः वयम् अग्रे गच्छामः। अग्रिमं सूत्रमस्ति संख्या अव्ययादेः ङीप् इति ङीप् प्रत्यय विधायकं सूत्रमेतत्। पूर्वोक्तसूत्रस्य अपवादः एषः। ङीषः अपवादः इति उक्तम्। ङीषः अपवादः। संख्या अव्ययादेः ङीप् इति अस्ति सूत्रम्। संख्या अव्ययादेः ऊधोन्तात् स्त्रियां ङीप् स्यात् इति अर्थः। संख्या अव्ययादेः इति पंचमी एकवचनं। संख्या अव्ययादेः इति पंचमी एकवचनं। संख्या च अव्ययं च। संख्याव्ययं संख्या च अव्ययं च आदेः इति उक्तम्। संख्या आदौ भवति अथवा संख्या आदौ भवति इति संख्यादि, अव्ययं संख्या अनन्तरम् अव्ययम् आदौ भवति यस्य बहुव्रीहि समासस्य आदौ भवति तादृश बहुव्रीहेः इत्यर्थः। बहुव्रीहि समासः समासस्य पूर्वपदम् एकं तु संख्यावाचकं स्यात्, अन्यथा अव्ययं स्यात्। तादृश बहुव्रीहेः ऊधसः किं भवति इति उक्तम्। ऊधसः किं भवति, ऊधसः ङीप् स्यात्। ङीप् स्यात् अर्थात् संख्याव्ययादेः ऊधसो अन्तात् ङीप् स्यात् इति अन्वयः सूत्रस्य। ऊधसः इति अनुवर्तते, बहुव्रीहेः इति अनुवर्तते। प्रत्ययः परश्च आद्युदात्तश्च ज्ञाप्रातिपदिकात् स्त्रियाम् अनुपसर्जनात् इति एते अधिकाराः। एतेषु अधिकारेषु तत्र पूर्वसूत्रं तु सामान्यमस्ति। तत्र किम् उक्तम्, पूर्वसूत्रं बहुव्रीहेरुधसः ङीष् इति उक्तम्। अत्र किम् उच्यते, तत्र किञ्चित् विशेषनियमः क्रियते। अत्रापि ऊधशब्दः अस्ति, बहुव्रीहि समासः अपि अस्ति। तर्हि पूर्वसूत्रेण ङीष् प्रत्ययः भवितुम् अर्हति। पूर्वसूत्रेण ङीष् प्रत्ययः भवितुम् अर्हति। तर्हि पूर्वेण ङीषि प्राप्ते इति तदर्थमेव काशिकाकारः एतद् वाक्यम् अत्र दत्तम्। पूर्वेण पूर्वसूत्रेण, पूर्वसूत्रेण इत्युक्ते बहुव्रीहेरुधसो ङीष् इति सूत्रेण ङीषि प्राप्ते, ङीष् प्रत्यये प्राप्ते ङीप् विधीयते, ङीप् विधीयते इति अस्ति। कस्य, संख्यादेः अव्ययादेश्च बहुव्रीहेः ऊधशब्दान्तात् ङीप् प्रत्ययः भवति इति तस्य आशयः। संख्यादेः अव्ययादेश्च बहुव्रीहि समासः, बहुव्रीहि समासस्य पूर्वपदं संख्या भवतु अथवा अव्ययं भवतु, तादृश ऊधशब्दान्त बहुव्रीहि, तस्मात्
किं भवति ङीपु प्रत्ययः भवति इति अस्ति। उदाहरणं संख्यातेः इत्यस्य द्यूध्नी इति एकम् उदाहरणं दत्तम्। अव्ययादेः उदाहरणं दत्तम् अत्यूध्नी इति दत्तमस्ति। इति उदाहरणद्वयमस्ति। अत्युद्यूध्नी अनन्तरं त्रिऊध्नी त्रिऊध्नी इत्यादि अत्युध्नी निरूध्नी इत्यादि उदाहरणानि अत्र दत्तानि सन्ति। सिद्धान्तकौमुद्यां तु अर्थः न दत्तः। अर्थः वृत्तिः वयं काशिका वृत्तिमेव पश्यामः। एतद् वृत्तिः संख्यादेः अव्ययादेश बहुव्रीहेः ऊधशब्दान्तात् तत्र किं भवति संख्याव्ययादेः ऊधन्तात् स्त्रियां ङीप् स्यात् इति मनोरमायामपि तत्र बालमनोरमायामपि तस्य अर्थः दत्तः अस्ति। तस्मात् इतः वा काशिकातः वा बालमनोरमातः भवन्तः तत्र तस्य वृत्तिं स्वीकर्तुं शक्नुवन्ति। पश्यतु संख्याव्ययादेः ऊधोऽन्तात् स्त्रियां ङीप् स्यात् ङीषः अपवादः इति। बहुव्रीहेरूतसो ङीष् इत्यस्य अपवाद इत्यर्थः। तत्रापि स्वरे विशेषः तावदेव। यदा ङीपु भवति ङीषु भवति रूपे परिवर्तनं न भवति, अन्ते एकविधमेव दृश्येत, परन्तु भेदः नाम तदेव स्वरे विशेषः इति भेदः। स्वरे विशेषः इति अस्ति। स्वरविशेषः भवति, एकत्र अनुदात्तस्वरः भवति, पित्त भवति चेत् अन्यत्र अन्तोदात्तः भवति इति भेदः। तर्हि स्वरभेदः इति संख्याव्ययाः द्यूध्नी इति प्रथमम् उदाहरणं। द्यूध्नी द्यूध्नी द्वे ऊधसी यस्याः, द्वे ऊधसी यस्याः इति विग्रहवाक्यं। द्वे ऊधसी यस्याः इत्यर्थे यस्याः सा इति बहुव्रीहि समासः। बहुव्रीहि समासः तत्र यथा पूर्वं यदा वयं पूर्वं दृष्टवन्तः तद्वदेव अत्रापि भवति। कुण्डशब्दस्य स्थाने तत्र किं भवति द्वि इति भवति। तर्हि किं भवति द्वि ऊधस् इति भवति। तत्र द्वि ऊधस् इति स्थिते तत्र किम् अनङ्गादेशः भवति। अनङ्गादेशः भवति चेत् किं किं भवति द्वि ऊधस् तत्र समासः। तर्हि समासानन्तरं तत्र सन्धिः भवति। समासानन्तरं सन्धिः भवति चेत् कथं भवति एवं भवति खलु। करेक्ट्, मुद्रणं सम्यक् अस्ति खलु। द्विउ इति भवति किल, द्विउ इकारस्य यणादेशः। तर्हि द्विउ इति भवति। मुद्रणे दोषः अस्ति चेत् भवन्तः सूचयन्तु, सम्यक् अस्ति इत्येव भासते। तर्हि कथं भवति समासोत्तरं द्यूधस् इति भवति। द्यूधस् इति भवति। द्यूधस् इति स्थिते तत्र पुनः यदा वयं पूर्वम् उक्तवन्तः अनङ्गादेशः भवति। अत्र बहुव्रीहि समासः ऊधस् शब्दः भवति। तेन कारणेन तत्र ऊधसो अनङ्ग इति सूत्रेण अनङ्गादेशः भवति। अनङ्गादेशः भवति चेत् तत्र अन इति भवति। पुनः अग्रे क्षम्यतां, सकारस्य स्थाने भवति खलु। सकारस्य पुनः पूर्वरूपम् एकादेशः, तत्र अन्तादेशः, तत्र अनङ्गान्तादेशः भवति। तर्हि किं भवति एकक्षणं
धन इति भवति इति भवति तस्मात् नीष् नीप् प्रत्ययः अहम् इदानीं नीप् इत्येव कृतवान् प्रत्ययः नीप् प्रत्ययः भवति इदानीं पुनः अल्लोपो अनः इति सूत्रेण तत्र किं भवति अल्लोपो अनः इति सूत्रेण ज्ञू सम्यक् आसीत् इति मन्ये द्यू ध न ई एवं भवति द्यूध्नी इति भवति द्यूध्नी इति तत्र भवति मिलित्वा नका तत्र द्यूध्नी इति भवति द्यूध्नी इति प्रातिपदिकं द्यूध्नी इति प्रातिपदिकात् पुनः सुप्रत्ययस्य लोपे द्यूध्नी इति तत्र रूपं भवति प्रथम एकवचनं द्यूध्नी इति अग्रिमः शब्दः एतत् संख्यादि तस्य उदाहरणमस्ति अव्ययादेः उदाहरणमस्ति अत्यूध्नी इति उदाहरणमस्ति अत्यूध्नी तत्र केवलम् अहं तत्र विग्रहवाक्यं दर्शयामि तत्र किमस्ति अतिशयितम् ऊथः यस्याः सा अतिशयितम् ऊथः यस्याः सा गौविशेषणं सर्वं गौविशेषणम् अतिशयितम् ऊथः यस्याः सा इत्यर्थे तत्र बहुव्रीहिसमासे अति एवमेवं पूर्वोक्तप्रकारेण तत्र एवं भवति अति ऊथस् तदनन्तरम् अन्य सर्वं समानम् अत्यूथस् इति भवति अन्यत् पुनः अनङ्गादेशानन्तरं पुनः पूर्वरूपं तत्र तत्सर्वं यथा पूर्वं तत्र भवति अत्यूध्नी इति रूपं भवति तर्हि तत्र इदानीं प्रक्रिया तत्र दर्शनीया इति नास्ति कारणं पूर्वोक्तप्रकारेण अस्यापि प्रक्रिया अनुसरणीया इति वयम् अग्रे गन्तुं शक्नुमः तत्र दलप्रयोजनं प्रतिपादयति तत्र बहुव्रीहेः इत्येव इति किमर्थम् इति प्रश्नः बहुव्रीहेः इत्येव इति किमर्थं बहुव्रीहेरित्येवेति अर्थात् बहुव्रीहेः इति अनुवर्तत एव किमर्थम् अन्येषु समासेषु अयं नियमः न भवति अन्येषु बहुव्रीहेरित्येव यदि तत्पुरुषः तत्पुरुषसमासः भवति तत्रापि एवमेवं दृश्यते तथा न भवति यदा अत्यूधाः इति शब्दः अस्ति अत्यूधाः इति ऊधः अतिक्रान्ता इत्यर्थे अत्यादयः क्रान्ताद्यर्थे द्वितीयया इति तत्र वार्तिकमस्ति तेन वार्तिकेन तत्र तत्पुरुषसमासः भवति ऊधः अतिक्रान्ता इति विग्रहः ऊधः अतिक्रान्ता इति विग्रहे अत्यूध इति शब्दः अस्ति परन्तु तत्र कः अर्थः अत्यूधस्य शब्दस्य प्रातिपदिकस्य अत्यूधस्य इत्युक्ते तत्र समासः तत्पुरुषः ऊधः अतिक्रान्ता इत्यर्थे अत्यादयः क्रान्ताद्यर्थे द्वितीयया इति वार्तिकेन तत्र समासः भवति अयं समासः तत्पुरुषसमासः न तु बहुव्रीहिसमासः यदि सूत्रे बहुव्रीहेः इति नास्ति तर्हि किं भवति पूर्वोक्त अनङ्गादेशः ङीपु प्रत्ययः सर्वम् अत्रापि भवितुम् अर्हति तत्पुरुषसमासे तथ्य निवारणार्थं व्यावृत्तिनिमित्तं तत्र सूत्रे किमस्ति बहुव्रीहेः पदं तत्र योजितमस्ति इति दलप्रयोजनं तत्र प्रतिपादितमस्ति बहुव्रीहेरित्येव तर्हि तत्र ऊधो अधिक्रान्ता अत्यूधाः इति तत्र भवति तत्र
तस्मिन् अर्थे समासः भवति, प्रातिपदिकत्वात् सुप्रत्ययः भवति, असन्त शब्दः भवति इति कृत्वा तत्र उपधा दीर्घः भवति, तत्र पुनः सुलोपः भवति, तर्हि पुनः सुप्रत्ययस्य विसर्गे अत्युधाः इति तत्र कृतं भवति। एतत् तावत्पर्यन्तम् अत्र एतस्य विवरणम् अस्ति। एतावदेव अस्ति ङीषः अपवादः। अस्तु, अग्रिमं सूत्रमस्ति दामहायनान्ताच्च इति सूत्रमस्ति। दामहायनान्ताच्च अत्र नीप् प्रत्ययविधायकं सूत्रमेतत्। चकारग्रहणेन नीप् इति पूर्वसूत्रे तत्र पूर्वसूत्रमिव अत्र दाम हायनान्तात् पूर्वसूत्रात् तत्र संख्यादेः अनन्तरं नीप् इति द्वयम् अनुवर्तते। तत्र संख्यादेः अनन्तरं नीप्, तत्र संख्याव्ययादेः इत्यस्मात् तत्र संख्यादे इति संख्याग्रहणम् अनुवर्तते। नियमः अस्ति क्वचित् एकदेशोऽपि अनुवर्तते इति। एकदेशस्यापि अनुवृत्तिः कर्तुं शक्यते। संख्याव्ययादेः इति अस्ति तत्र, परन्तु केवलं तत्र संख्यादेः इति तत्र अनुवृत्तिः अस्ति, पूर्णं नास्ति, अव्ययस्य अनुवृत्तिः नास्ति। तर्हि तत्र अस्ति नियमः किमस्ति, एकयोगनिर्दिष्टानां सह वा प्रवृत्तिः सह वा निवृत्तिः इति नियमः अस्ति। संख्याव्ययादेः इति एकयोगनिर्देशः अस्ति खलु। तर्हि क्वचित् एकदेशोऽपि अनुवर्तते, कुत्रचित् एकदेशः अपि अनुवृत्तिः अस्ति तत्र, तदर्थं तत्र स्वरेण तत् सूच्यते इति अस्ति। अस्तु, तर्हि संख्याग्रहणम् अनुवर्तते। संख्याव्ययादेर् इति संख्याग्रहणम् अनुवर्तते। अत्र संख्याव्ययादेः इति दत्तमस्ति, परन्तु तथा नास्ति, संख्यादि एव अस्ति तत्र। अव्ययग्रहणं तु नास्ति, तत्र अव्ययग्रहणस्य अनुवृत्तिः नास्ति। तस्य प्रयोजनमपि अग्रे तत्र प्रतिपादयति। संख्या अव्ययग्रहण अननुवृत्तेः उद्दामा वडवा इत्यत्र डाप् निषेधावपि पक्षे स्तः इति तत्र एकं वाक्यं कौमुद्यां दत्तमस्ति। समयानुसारं विवरणं करिष्यामि। दामहायनान्तात् इति अस्ति, अर्थात् पूर्वशब्दः संख्या, तदनन्तरम् उत्तरपदम् एकं तु दाम इति शब्दः। दाम इत्युक्ते रज्जु इत्यर्थः। हायन इति हायन शब्दस्य प्रयोगः सामान्यतः वयोवाचकशब्दः। वर्ष यदा तत्र एवमस्ति, किं वदति, द्विहायनी बाला इति वयोवाची शब्दः। द्विवर्षीया बाला इत्यर्थः। द्विहायनी बाला इत्युक्ते तत्र द्विवर्षीया इत्यर्थः। हायन शब्दस्य तथा प्रयोगः अस्ति। तत्र महाभाष्ये तत्र अस्ति खलु एकहायनी इति प्रयोगः अस्ति खलु। कुत्र तत्र किमस्ति, तदस्ति खलु व्याकरणाध्ययनस्य प्रयोजनानि इत्यत्र तत्र गाम् एकहायनीं गाम् आलभेत इति तत्र अस्ति खलु। तत्र किमस्ति, तत्र एक स्मरणं भवति। अस्तु नाम द्विहायनी, हायन शब्दः वयो वर्षवाचकः, वयोवाचक इति तत्र अस्ति। तत्र पश्यामः वयं ङीप् इति अनुवर्तते, बहुव्रीहेः इति अनुवर्तते अनुपसर्जनात्।
प्रत्ययः परश्चाद्युदात्तश्च ज्ञाप्रातिपदिकात् तत्र स्त्रियाम् अनुपसर्जनात् इति सर्वमत्र भवति। अत्र संख्यादि तत्र ऊधसः इति निवृत्तम्, इदानीं सः शब्दः अत्र न भवति। संख्याग्रहणम् अनुवर्तते, न अव्ययग्रहणम् इति काशिका दृष्टवन्तः भवन्तः उक्तवान् अहम्। संख्यादेः बहुव्रीहेः दामशब्दान्तात् हायनशब्दान्तात् च स्त्रियां तत्र ङीपु प्रत्ययः भवति इति अस्ति। स्त्रीतुविवक्षायां ङीपु प्रत्ययः भवति इति अस्ति। तत्र एवमस्ति। एवं तत्सूत्रार्थः स्पष्टः। पूर्वपदं संख्यावाचकं स्यात्, उत्तरपदं दामशब्दः वा हायनशब्दः भवति, तादृश बहुव्रीहि। तस्मात् स्त्रियां तत्र ङीपु प्रत्ययः भवति इति सूत्रस्य अर्थः। तत्र दामान्ते डापु प्रतिषेधयोः प्राप्तयोः हायनान्ते टापि प्राप्ते वचनम्। अत्र किमर्थमिदं सूत्रं? दामशब्दः यदि अन्ते भवति तत्र डापु प्रतिषेधः, डाबुबाभ्याम् अन्यतरस्याम् इत्यनेन डाप्, अन उपधालोपिनो अन्यतरस्याम् इति सूत्रेण ङीप्, अनो बहुव्रीहेः इति सूत्रेण ङीप् निषेधः, एतत् सर्वं तत्र भवितुम् अर्हति। दामन् शब्दान्तात् डाबुबाभ्याम् अन्यतरस्याम् इति डाप् प्रत्ययः भवति। अन उपधालोपिनो अन्यतरस्याम् इति ङीप् विकल्पेन भवति। अनो बहुव्रीहेः इति सूत्रेण तत्र किं भवति? ङीप् निषेधः अस्ति। तर्हि तत्र एवं ङीप् डाप् ङीप् विकल्पः, डीप डाप् ङीप् प्रतिषेधः इति एतत् सर्वं तत्र भवति। तदेव डाप् प्रतिषेधविकल्पेषु इति अस्ति। डाप् प्रत्ययः भवति, ङीप् विकल्पः भवति, प्रतिषेधः भवति, ङीप् विकल्पः भवति। तर्हि तदेव डाप् प्रतिषेधविकल्पेषु प्राप्तेषु नित्यार्थं वचनं, नित्यविधि अस्ति एषः ङीप् प्रत्ययः। अत्र कोऽपि विकल्पः नास्ति। नित्यविधि निमित्तम् इदं सूत्रम्। तर्हि हायनान्त शब्दात् तु अदन्तं भवति। हायन इति शब्दः अदन्तशब्दः। तेन कारणेन अजाद्यतश्टाप् इति सूत्रेण टापु प्रत्ययः तत्र भवितुम् अर्हति। तस्य अपवादरूपेण अत्र ङीप् प्रत्ययः विधीयते इति तत्र वाक्यद्वयम् अस्माभिः ज्ञातव्यम्। संख्याव्ययादेरायनान्तरा च ङीप् स्यात्, दामान्ते डाप् प्रतिषेधयोः प्राप्तयोः हायनान्ते टापि प्राप्ते वचनमिदम् इति उक्तम्। एतावत् तस्य विवरणमस्ति। उदाहरणं पश्यामः। तत्र उदाहरणम् एवमस्ति। संख्या द्विदाम्नी इति उदाहरणं। द्विदाम्नी, द्विदाम्नी, द्वे दामनी यस्याः इति। अर्थात् यदा यदा तत्र रज्जुद्वयम् उपयुज्य यस्याः महिष्याः वा महिषस्य वा स्त्रीस्तमस्ति गावः वा बन्धनं करोति इति तादृशी गौ अथवा महिषी इत्यर्थे द्विदाम्नी इति प्रयोगः भवति। द्वे दामनी यस्याः इति विग्रहवाक्यम्। द्वे दामनी यस्याः इति तत्र विग्रहवाक्यमस्ति। द्वे दामनी यस्याः इति बहुव्रीहिसमासः। तत्र डाप् ङीप्, ङीपः निषेधः इति एतत् सर्वं तत्र भवितुम् अर्हति। एतत् सर्वं बाधित्वा अनेन सूत्रेण तत्र ङीप् प्रत्ययः भवति। तत्र कथं भवति? द्वे रूपमस्ति, द्विदाम्नी इति अस्ति खलु।
तत्र द्वि औ दामन् औ इति भवति। तस्य समासः भवति बहुव्रीहि समासः अनेकमन्यपदार्थे। तर्हि तत्र पुनः द्वि तत्र कथं भवति द्वि दामन् इति भवति समासोत्तरम्। अहं ततः एव आरम्भं करिष्यामि। द्वि दामन् इति भवति सामासिकं रूपं तत्र अस्ति, समस्तं रूपम् अत्र दृश्यते। द्विदामन् इति अस्ति। द्विदामन् इति अन्नन्तशब्दः। तर्हि पूर्वोक्तप्रकारेण डाप् ङिप् ङीप् निषेधः एतत् सर्वं भवति वैकल्पिक ङीप्। ङीप् इत्युक्ते वैकल्पिक ङीप्। तर्हि अत्र नित्यम् अनेन सूत्रेण ङीप् विधीयते। ङीप् इति इ इति अवकृतवान् अनुबन्धलोपे। द्विदामन् इ इति भवति। अल्लोपो अनः इति तत्र किं भवति अकारलोपः भवति। अकारलोपः भवति चेत् द्वि दाम इति भवति। द्विदाम इति अकारलोपः, तर्हि द्विदाम्न इति भवति। मिलित्वा वर्णसंयोजने वर्णमेलने द्विदाम्नि इति भवति। द्विदाम्नि इति प्रातिपदिकं भवति। तस्मात् सुप्रत्ययस्य हल्ङ्यादिलोपे द्विदाम्नि इति प्रथमा एकवचनं रूपं द्विदाम्नि इति। तत्र अव्ययग्रहण अननुवृत्तेः इति अस्ति, तस्य प्रयोजनं वदति। तत्र एवमस्ति, अव्ययग्रहण अननुवृत्तेः उद्दामा वडवा इत्यत्र डाप् निषेधावपि पक्षे स्तः इति। तत्र एवमस्ति। तत्र कथम् अस्ति उद्दामा वडवा, तत्र डाप् अपि भवति, डाप् अपि भवति पक्षे एतत् सर्वं भवति। तत्र किमर्थं तत्र अव्ययग्रहणं नास्ति, तेन कारणेन अयं नित्यनियमः तत्र न भवति। अयं नित्यनियमः अत्र ङीप् न भवति। तत्र प्रत्युदाहरणमस्ति। किमस्ति तत्र उद्दामा वडवा इति अस्ति। उद्दामा वडवा, वडवा इति अश्व, वडवा इति अश्व, तस्य विशेषणमस्ति उद्दामा इति। उत्क्रान्तं दाम यस्याः इति विग्रहवाक्यम्। उत्क्रान्तं दाम यस्याः इत्यर्थे इति विग्रहे तत्र तत्र किं किं भवति, तत्र किं भवति, तत्र वडवा इति ङाप् निषेधौ अपि पक्षे स्तः। तत्र एतत् सर्वं भवति। तत्र डाप् अपि भवति, ङीप् निषेधः अपि भवति, अनन्तरं वैकल्पिकः अपि भवति। तत् सर्वं विकल्पेन तत् सर्वं भवति। कारणं तत्र कः अर्थः, तत्र अव्ययग्रहणं नास्ति। उत् इति अस्ति खलु, अत्र अव्ययादि बहुव्रीहि अस्ति इति वयं जानीमः। तत् पूर्वम् अग्रे गच्छामः। हायनान्तशब्दस्य उदाहरणमस्ति द्विहायनी बाला। तर्हि पूर्वोक्त उदाहरणस्य किं किं रूपं भवति, उद्दामा वडवा इति भवति, उद्दाम्नि इत्यपि भवति। उद्दामा वडवा इत्यपि भवति, ङीप् भवति चेत् उद्दाम्नि इति भवति। अस्तु, तर्हि अग्रे गच्छामः। हायनान्तस्य उदाहरणमस्ति द्विहायनी इति अस्ति। द्वौ हायनौ यस्याः, द्वौ हायनौ यस्याः इत्यर्थे विग्रहं तत्र। तर्हि तत्र समासः भवति चेत् द्वि
द्विहायन इति शब्दः भवति। हायनान्तशब्दः संख्यावाची अस्ति, बहुव्रीहि समासः अस्ति इति कृत्वा अनेन सूत्रेण रामहायनान्ताच्च इति सूत्रेण तत्र नित्यं ङीप् भवति। ङीप् तत्र टाप् अपि नित्यमेव आसीत्, तस्य अपवादः। वस्तुतः अत्र अजाद्यतष्टाप् इति सूत्रेण टाप् भवितुमर्हति, टाप् भवितुमर्हति, परन्तु तस्य बाधा भवति अनेन सूत्रेण। तत्र नित्यं ङीप् इ इति भवति। इ भवति चेत् यस्यति च इति अकारलोपः द्विहायनी इति भवति। द्विहायनी इति नकारोत्तराकारस्य यस्यति च इति अकारलोपः। तर्हि द्विहायन इ द्विहायनी इति प्रातिपदिकं, तस्मात् सुप्रत्यये तस्य लोपे द्विहायनी इति प्रथमा एकवचनं रूपम्। द्विहायनी बाला, द्विहायनी बाला इति तस्य उदाहरणमस्ति। अग्रे पश्यामः। द्विहायनी बाला एतावदुक्त्वा अत्र वार्तिकद्वयम् अस्ति, तद् वयं पश्यामः। वार्तिकद्वयं तत्र चर्चायाम् अस्ति। त्रिचतुर्भ्यां हायनस्य नत्वं वाच्यम् इति अस्ति। त्रिशब्दः, चतुर्शब्दः, द्विहायनी इतिवत् त्रिहायणी इति भवति, चतुर्हायणी इति भवति। तत्र वार्तिकमस्ति त्रिचतुर्भ्यां परस्य हायनस्य नत्वं वाच्यम् इति। हायन शब्दे यः नकारः भवति तस्य नत्वं भवति इत्यर्थः। त्रिचतुर, तत्र त्रिचतुर्भ्यां हायनस्य नत्वं वाच्यम् इति अस्ति। तत्र एवमस्ति, पश्यतु। अत्र त्रिहायणी इत्यत्र भिन्नपदत्वाद् नत्व अप्राप्तौ आह इति अस्ति। तत्र कथनस्य आशयः एवमस्ति, तत्र समानपदं नास्ति, तेन कारणेन तत्र भिन्नपदत्वम् अस्ति। भिन्नपदत्वम् अस्ति इति कृत्वा तत्र किं वदति, भिन्नपदत्वम् अस्ति इति कृत्वा तत्र विशेषतया विधीयते, अत्र नकारस्य नत्वं विधीयते इत्यर्थः। त्रिहायणी इत्यत्र भिन्नपदत्वात् नत्व अप्राप्तौ, नत्वविधायक सूत्राणि सन्ति, तैः सूत्रैः तत्र नत्वप्राप्तिः न भवति इति कृत्वा अत्र विशेषतया तत्र वार्तिकम् उच्चारितमस्ति। त्रिचतुर्भ्यां हायनस्य नत्वं वाच्यम्। तर्हि तत्र त्रिहायन शब्दस्य स्थाने, द्विहायन शब्दस्य स्थाने तत्र त्रि इति भवति। त्रिहायन इ भवति। त्रिहायन इ इति स्थिते तत्र किं भवति, तत्र नकारस्य स्थाने अनेन वार्तिकेन किं भवति, नकारस्य स्थाने नकारः भवति। नकारः भवति चेत् अत्र त्रिहायणी इति भवति। तस्मात् सुप्रत्यये त्रिहायणी इति। तत्र द्वौ हायनौ इव अत्र त्रयः हायनः इति भवति। अत्र त्रयः हायनः इति त्रिहायनी, अन्यथा तत्र चत्वारः हायनाः यस्याः इति चतुर्हायणी इति रूपं भवति। चतुर्हायणी इत्यपि भवति। तत्र हायनस्य नत्वं वाच्यम् इति अस्ति।
परन्तु इतोपि वार्तिकं तत्र इतोपि एकं वार्तिकं तत्र इतोपि किञ्चित् मर्यादितं करोति तं नियमं कथमस्ति सर्वेपि हायनशब्दानां तथा एवं न भवति तत्र वार्तिकमस्ति वयोवाचकस्यैव हायनस्य ङीप्नत्वं चेष्यते तत्र सर्वेषामपि हायनान्तशब्देभ्यः तत्र हायनशब्दः भवति चेत् किं न भवति तत्र वयोवाचकः भवति चेदेव भवति अन्यत्र न भवति यत्र वयोवाचकः इति यदा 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 त्रिवर्षीया बालिका इत्यादिषु वयोवाचकत्वम् अस्ति तत्र यदा तस्य यदा त्रिहायना शाला अस्ति द्विहायना शाला अस्ति तस्य वयोवाचकत्वं नास्ति 2 साल पुराना 3 साल पुराना एतादृशे अर्थे तस्य पुरातनत्वं दर्शयति तत्र वयोवाचकत्वं नास्ति तस्मात् तादृशप्रयोगेभ्यः ङीप् प्रत्ययः अपि न भवति नत्वमपि न भवति इति पुनः वार्तिकम् वयोवाचकस्यैव हायनस्य ङीप् नत्वं च इष्यते इत्युक्ते तद्भिन्नस्य वयोवाचकभिन्नस्य हायनस्य ङीप् प्रत्ययोऽपि न भवति नकारस्य नत्वमपि न भवति टाप् प्रत्ययः भवति अजाद्यतष्टाप् इति तत्र पश्यतु वयोवाचकस्यैव इति इष्यते इति भाष्यकृतः इत्यर्थः तत्र वयोवाचकस्य इति तत्र उक्तं शाले इत्यत्र तु ङीप्णत्वं च स्याताम् इत्यतः कारण अन्यथा किं भवति ननु एवं द्विहायना शाला इत्यत्रापि ङीप् स्यात् त्रिहायणी शाला इत्यत्र ङीप्णत्वं च स्याताम् इत्यतः आह तत्र वार्तिक उपस्थितेः निमित्तं सूचयति बालमनोरमा किमर्थम् इदं वार्तिकम् तर्हि तस्य विवरणं ननु एवमपि तत्र किं भवति द्विहायना बाला इत्यस्य स्थाने द्विहायना शाला इत्यत्रापि ङीप् भवितुमर्हति त्रिहायणी शाला इत्यत्र ङीपपि भवति णत्वमपि भवति खलु तर्हि तस्मिन् सन्दर्भे तत्र आचार्यः इदं वार्तिकम् उच्यते आचार्येण उच्यते वयोवाचकस्यैव हायनस्य ङीप्नत्वं च इष्यते इति तेन किं भवति तत्र वयसः अन्यत्र किं न भवति ङीपपि न भवति नत्वमपि न भवति तर्हि किं भवति अजाद्यतष्टाप् इति टाप् भवति द्विहायना शाला त्रिहायना इत्यत्र ङीपपि न भवति नत्वमपि न भवति त्रिहायना शाला इति चतुर्हायना शाला तत्रापि एवमेव चतुर्हायना शाला इत्यत्रापि ङीपपि न भवति नत्वमपि न भवति चतुर्हायना शाला इति तत्र एव अस्ति इति तावत् उक्त्वा इदं सूत्रं तत्र सम्पन्नं तत्र अग्रे वयं गच्छामः नित्यं संज्ञा छन्दसोः इति अग्रिमं सूत्रम् नित्यं संज्ञा छन्दसोः इति अग्रिमं सूत्रम् तत्र द्विपदं सूत्रम् नित्यम् इति नित्यम् इति प्रथमा एकवचनं संज्ञा छन्दसोः इति सप्तमी द्विवचनं संज्ञा छन्दसोः इति तत्र एवमस्ति पूर्व बहुव्रीहेः इति अनुवर्तते पूर्वसूत्रात् अनः इत्यपि अनुवर्तते तत्र बहुव्रीहेः इति अनुवर्तते अनन्तरम् अनः इत्यपि अनुवर्तते उपधा अन उपधा लोपिनः इति सूत्रात् उपधा लोपिनः इत्यपि अनुवर्तते अनुपसर्जनात् इत्यादि
तर्हि एवं तस्य अन्वयः भवति अनुवृत्त्यनन्तरम् अन्नन्तात् बहुव्रीहेः उपधालोपिनः संज्ञाछन्दसोः नित्यं ङीप् स्यात्। अन उपधालोपिनो अन्यतरस्याम् इति सूत्रम्। सूत्रम् आगतं वा अथवा आम् आम् आगतमस्ति। भवति न? अन उपधालोपिनः इति अहं सम्यक् न स्मरामि। अस्तु, पूर्वमेव आगतमस्ति। अन उपधालोपिनो अन्यतरस्याम् इति सूत्रमस्ति। तस्य सूत्रस्य तत्र विकल्पेन विधिः अस्ति। अत्र किमस्ति? अत्र वैकल्प्य, अत्र नित्यविधिः अस्ति इति भेदः, इति तस्य विषयः। अन उपधालोपिनो अन्यतरस्याम् इति अन उपधालोपिनः इत्यस्य अनन्तरं तत्र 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 विकल्पविधिः अस्ति। तर्हि तस्मादेव तत्र एतदस्ति। तर्हि सूत्रार्थं पश्यामः। अन्नन्तात् बहुव्रीहेः उपधालोपिनः संज्ञायां विषये छन्दसि च, छन्दो विषये छन्दसि च नित्यं ङीप् प्रत्ययः भवति। विकल्पस्य अपवादः इति। विकल्पस्य अपवादः इत्युक्ते कस्य विकल्पस्य अपवादः? अन उपधालोपिनः अन्यतरस्याम् इति सूत्रेण यः विकल्पः विहितः तस्य अपवादः एषः इति। तत्र किमस्ति? नाम भवति, संज्ञा, अनन्तरं छन्दः वेदे। एवम् उभयत्र संज्ञाविषये छन्दोविषये च तत्र अन्नन्तात् बहुव्रीहेः किं भवति? उपधालोपिनः इति सूत्रार्थः। तत्र निमित्तं किमस्ति? बहुव्रीहि स्यात्, अन्नन्तं स्यात्, उपधालोपी अपि स्यात्। तादृशः समासः। किमस्ति? अन्नन्त बहुव्रीहि उपधालोपिनः। उपधालोपः भवितुमर्हति तस्य, तादृशः संज्ञायाम् एवं भवति। अत्र उदाहरणं दत्तमस्ति। सुराज्ञी नाम नगरी इति अस्ति। सुराज्ञी नाम नगरी इति उदाहरणं। सुराज्ञी नाम नगरी, सुराज्ञी इति एकं नगरस्य नाम, नगरी तस्याः नाम। शोभनः राजा यस्यां नगर्यां, सा नगरी सुराज्ञी नगरी इति अस्ति। शोभनः राजा, तत्र किमस्ति? सुराजन्। शोभनः इति भवति खलु, सु अनन्तरं राजन् शब्दः, सुराज इति शब्दः। सुराजन् इति, सुराजन् इति भवति। प्रातिपदिकान्तस्य इति कृत्वा तत्र नकारस्य लोपः भवति। नै, नकारस्य लोपः सुराजन् इत्येव भवति। सुराजन् इति भवति। तर्हि किं भवति? सुराजन् इति शब्दः इति प्रातिपदिकं। सुराजन् इति प्रातिपदिकात् एकवारं तदपि दृष्ट्वा वयं एकक्षणं सुराज मुद्रणं कुर्वन्नस्मि। तस्मात् ङीप् प्रत्ययः अनेन सूत्रेण। तत्र ङीप् प्रत्यये सति तत्र सुराजन् इ इति भवति। सुराजन् इ इति भवति चेत् नित्यं ङीप् अस्ति। अनन्तरं तत्र अकारलोपः, अल्लोपो नः, अल्लोपो अनः। तर्हि किं भवति? सु रा ज न इ इति भवति। तर्हि जकारस्य पुनः तत्र जकारोत्तर नकारस्य तत्र किं भवति? चुत्वं भवति। चुत्वं भवति चेत् सु रा सुराज्ञी इति भवति। राइट?
मिलित्वा सुराज्ञी इति भवति। तत्र सुराज्ञी सुराजन्य तद्विशेषतया लेखनीयं नास्ति, एवं भवति खलु। सुराज तदनन्तरं किं भवति, ञ भवति एवं। तत्रैव स्तोश्चुनाश्चुः इत्यस्य एवं भवति। तत्र सुराज्ञ इति भवति, मिलित्वा सुराज्ञी। तस्मात् सुप्रत्यये तत्र किं भवति, सुराज्ञी इति प्रथम एकवचनम्। अन्यत्र पूर्वेण विकल्प एव, केवलं संज्ञार्थे एव अयं नियमः अथवा वैदिक छन्दो विषये तद्भिन्नं यद्भवति तत्र तु किं नास्ति, तत्र तु अयं नियमः नास्ति, तत्र तु किं भवति, विकल्पेनैव भवति, विकल्पेन एव। वेदे तु शतमूर्ध्नि इति उदाहरणं। शतमूर्ध्नि इति शतमूर्धन् इति तत्र एवं प्रयोगः अस्ति। तत्र शतं मूर्धानः यस्याः सा इति विग्रहवाक्यं। शतं मूर्धानः यस्याः सा इत्यर्थे तत्र शतं मूर्धानः यस्याः सा इत्यर्थे शतमूर्धन् इति शब्दः। कः शब्दः? शतमूर्धन्। कथं भवति? शतमूर्धन् इति शब्दः। शतमूर्धन् मुद्रणे शतमूर्धन् इति शब्दः। एवमेव पूर्वोक्तप्रकारेण तत्रापि एवं भवति। शत यस्य इति चेत् अकारलोपः, तर्हि मूर्ध्नि इति भवति। अल्लोपनः इति खलु। अल्लोपनः इति शतमूर्ध्नि इति तत्र भवति। शतमूर्ध्नि इति अल्लोपः एवं शतमूर्ध्नि इति। एतेन सह वयम् अत्र तिष्ठामः। एवम् अन्यत्र तु पूर्वेण विकल्प एव इति इदं सूत्रम् अत्र समाप्तं। केवलमामक इत्यादि सूत्रेण सह वयं श्वः आरम्भं कुर्मः। इदानीं वयम् अत्र तिष्ठामः। अग्रिमम् शान्तिमन्त्रेण कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्ति शान्ति शान्तिः। धन्यवाद।